रक्तवर्णाद्वद्वेषीं कर्गकेटकधारिणी ध्यात्वा पीतेश्वरीं देवीं गन्धपुष्पादिनाथयेत् कीटशक्त्यै नमः अवाक्यसम्भूत्य अर्घ्यं दत्त्वा आवरणभोजार्थं प्रार्थ्य प्रथमावरणे ओं गं ईशानमुद्राधर्मा ईशानतलेविन्यस्य तत्प्रवृत्राधर्मा पूर्वतलेविन्यस्य अघोरहृदयाधर्मा दक्षिणतलेविन्यस्य वामदेव उद्याधर्मा उत्तरतलेविन्यस्य सद्योदानमोत्तरे नमः पश्चिमतलेविन्यस्य नेत्रेभ्यो नमः ईशानस्य उत्तरतलेविन्यस्य हृदयाधर्माग्नेयतलेविन्यस्य शिरसि नमः नेत्रस्य उत्तरतलेविन्यस्य शिखाधर्मा नैऋत्यतलेविन्यस्य कवचाधर्मा वायव्यतलेविन्यस्य अस्त्राधर्मा सर्वदक्षिणविन्यस्य प्रथमा देवताभ्यो नमः अवाक्यसम्बोध्य अर्घ्यं दत्त्वा द्वितीयावरणे पूर्वादेष्टकुम्भेषु भोगशास्त्रे नमः महारशास्त्रे नमः कृतशास्त्रे नमः वीरशास्त्रे नमः ऐश्वर्यशास्त्रे नमः वीरशास्त्रे नमः योगशास्त्रे नमः शयनशास्त्रे नमः अवाक्यसम्बोध्य